ऋणविमोचननृसिंहस्तोत्रं देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं त्रीनृसिंहं महावीरं नमामि रुणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकम् त्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्ध्रमालाधरं शङ्खचक्राध्वायुधारिणं श्रीहृसिंहं महावीरं नमामिणमुक्तये स्मरणात् सर्वपापद्मं कतृजविशनासनं श्रीहृसिंहं महावीरं नमामिरुणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनुसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीसं दैत्येश्वरविदारिणं श्रीनुसिंहं महावीरं नमामि रुणमुक्तये क्रूरग्रहैपीडितानाम् भक्तानाम् अभयप्रदम् श्रीनुसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेसं ब्रह्मरुद्रादिवन्दितं श्रीनुसिंहं महावीरं नमामि ऋणमुक्तये यदं पठते नित्यं ऋणमोचनसङ्गितम् ृणे जायते सत्यो, धनं शीघ्रमवाप्नुयात् देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवम् स्त्रीनृसिंहं महावीरं नमामिणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकम् श्रीनृसिंहं महावीरं नमामि रुणमुक्तये आन्द्रमालाधरं शङ्खचक्राज्वायुधारिणम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापग्नम् कतृजविशनासनं श्रीनुसिंहं महावीरम् नमामि रुणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनम् महावीरं नमामि प्रह्लादवरदं श्रीसं दैत्येश्वरविदारिणम् श्रीनुसिंहं महावीरं नमामि क्रूरग्रहै पीडितानां भक्तानाम् अभयप्रदम् श्रीनुसिंहं महावीरं नमामि रुणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनुसिंहं महावीरं नमामि रुणमुक्तये यदं पठते नित्यं ऋणमोचनसङ्गतम् अनृणे जायते सत्यो धनं शीघ्रमवाप्नुयात् देवताकार्यसिद्ध्यस् सभास्तम्भसमुद्भवं स्त्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकम् श्रीनृसिंहं महावीरं नमामि आन्त्रमालाधरं आन्द्रमालाधरं शङ्खचक्राज्वायुधारिणम् महावीरं नमामि स्मरणात् सर्वपापग्नम् कतृजविशनासनं श्रीनृसिंहं महावीरम् नमामि रुणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनम् श्रीनुसिंहं महावीरं नमामि रुणमुक्तये प्रह्लादवरदं श्रीसं दैत्येश्वरविदारिणम् श्रीनुसिंहं महावीरं नमामि रुणमुक्तये ग्रहैः पीडितानां भक्तानाम् अभयप्रदम् श्रीनुसिंहं महावीरं नमामि रुणमुक्तये वेदवेदान्तयज्ञेशम् ब्रह्मरुद्रादिवन्दितम् श्रीनुसिंहं महावीरं नमामि रुणमुक्तये पठते नित्यम् ऋणमोचनसङ्गितम् अनृणे जायते सत्यो धनं शीघ्रमवाप्नुयात् देवताकार्यसिद्ध्यस्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये भक्तानां वरदायकम् श्रीनृसिंहं महावीरं नमामि रुणमुक्तये आन्ध्रमालाधरं शङ्खचक्राज्वायुधारिणम् महावीरं नमामि स्मरणात् सर्वपापग्नम् कतृजविशनासनम् श्रीनुसिंहं महावीरम् नमामि रुणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनम् श्रीनुसिंहं महावीरं नमामि रुणमुक्तये प्रह्लादवरदं श्रीसं दैत्येश्वरविदारिणम् श्रीनुसिंहं महावीरं नमामि रुणमुक्तये पीडितानां भक्तानाम् अभयप्रदम् श्रीनृसिंहं महावीरं नमामि रुणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनुसिंहं महावीरं नमामि रुणमुक्तये यदं पठते नित्यम् ऋणमोचनसंहितम् अनृणे जायते सत्यो धनं शीघ्रमवाप्नुयात् देवताकार्यसिद्ध्यसं सभास्तम्भसमुद्भवं स्त्रीनृसिंहं महावीरं नमामि ऋणमुक्तये भक्तानां वरदायकम् श्रीनृसिंहं महावीरं नमामि आन्त्रमालाधरं आन्द्रमालाधरं शङ्खचक्राज्वायुधारिणम् महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापद्मं कर्तॄजविषनासनं श्रीनुसिंहं महावीरम् नमामि रुणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनम् श्रीनुसिंहं महावीरं नमामि रुणमुक्तये प्रह्लादवरदं श्रीसं दैत्येश्वरविदारिणम् श्रीनुसिंहं महावीरं नमामि रुणमुक्तये क्रूरग्रहै पीडितानां भक्तानाम् अभयप्रदम् श्रीनुसिंहं महावीरं नमामि नमामिरुणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनुसिंहं महावीरं नमामि रुणमुक्तये यदं पठते नित्यम् ऋणमोचनसङ्गतम् अनृणे जायते सत्यो धनं शीघ्रमवाप्नुयात्